प्यारे भक्तों, हिंदू धर्म में किसी भी देवता से पहले भगवान गणेश की पूजा की जाती है। भगवान गणेश ज्ञान के देवता हैं और उनकी पूजा एवं मंत्र का जाप करने से किसी भी बाधा को आसानी से दूर करने में मदद मिलती है। माना जाता है कि वे हिंदू धर्म के सबसे अधिक पूजे जाने वाले देवता हैं। अन्य देवताओं से जुड़े किसी भी अनुष्ठान को शुरू करने से पहले भगवान गणेश का सम्मान किया जाता है, क्योंकि गणेश भगवान के प्रति उनकी माता पार्वती का अपूर्व प्रेम देखकर भगवान शिव ने उन्हें यह आशीर्वाद दिया था। गणेश भगवान के मंत्रों का जाप यदि कोई भक्त पूर्ण श्रद्धा के साथ करे तो ऐसे भक्त पर भगवान गणेश असीम कृपा प्रदान करते हैं। आज हम आपको जो मंत्र सुनाने वाले हैं उस मंत्र का मात्र 108 बार जाप करने से गणेश भगवान स्वयं आप पर अपनी कृपा दृष्टि बनाए रखेंगे। इस मंत्र के जाप से आपका हर कार्य पलक झपकते ही पूरा हो जाएगा। धन की कोई कमी जीवन में नहीं रहेगी। परिवार में सुख शांति सदैव बनी रहेगी। लेकिन एक बात का ध्यान रखना है, यदि इस मंत्र का किसी कारण से जाप करने में असमर्थ हैं तो इसे अपने मोबाइल में लगाकर 108 बार चलाना है, क्योंकि ऐसा करने से भी आपको गणेश भगवान द्वारा यह सभी लाभ प्राप्त होंगे जो जाप करने से मिलते हैं। तो चलिए इस मंत्र की शुरुआत करते हैं। अनेन मन्त्रेण मम सर्वकार्याणि सिद्ध्यन्तु। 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 अनेन मन्त्रेण मम सर्वकार्याणि सिद्ध्यन्तु।